सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वम् यद्भूतं यच्च भव्यम् भूतावृतत्वस्येषानः यदम्हेनातिरोहति एतावानस्य महिमा अथोऽज्यायगश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यावृतं दिवि त्रिपादोऽर्धबुधैर्पुरुषः पादो शेहाभवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराटजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भो विमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्य सीदाज्यम् ग्रीष्मयित्मशरद्धविः सप्तास्यासन् परिधजः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबद्धं पुरुषं पशुं तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता स अध्यार्षजश्चये तस्मात् यज्ञात् तद्बहुतः सम्भृतं बृहदाज्यम् पशुगस्ताधिश्चक्रे वायव्याने आरण्यान् ग्राम्याश्चये तस्मात् यज्ञात् तद्बहुतः ऋजः सामानि जिज्ञिरे छन्दागंसि जिज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेचो भजादतः गावो हजज्ञिरे तस्मात् तस्माज्जात अजावयः यत्पुरुषं व्यददुः कथिकाव्यकल्पयन् मुखं किमस्य कौ बाहू काभूरूपादावुच्येते ब्रह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत
चन्द्रमा मनसो जातः पक्षो सूर्योदजायत मुखादिन्द्रश्चाग्निश्च प्रहणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोर्द्वयः समवर्तत पद्भ्याम्भो व्यर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्धन्तमसस्तु पारे सत्त्वानि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्य मुदा जहार चक्रः प्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयत्नाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतपृथिव्यै रसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजातमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असंवशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम्
इष्टम् मनीषाण अमुम् मनीषाण सत्त्वम् मनीषाण सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् प्रभुम् विश्वतः परमम् नित्यम् विश्वन्नारायणगम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् पराजनम् नारायणपरम् ब्रह्म तत्त्वम् नारायणः परः नारायणपरो ज्योति आत्मा नारायणः परः यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगम् हृदयम् चाप्यथोमुखम् अथो नित्याविधस्यान्तु न अभ्यामुपरि तिष्ठति हृदयम् तद्विजानीयात् विश्वस्यायतनम् महत् सन्ततगम् सुलाभिस्तुलम् पत्य कोशसन्निभम् तस्यान्ते सुशिरगम् सूक्ष्मम् तस्मिन् सत्त्वम् प्रतिष्ठितम् तस्य मध्ये महानग्र विश्वातो मुखः सोऽग्रभुग्विभजन् तिष्ठन् नाहारमजरः कविः सन्तापयति स्वम् देहमापावदधमस्तकम् तस्य मध्ये वह्निशिखा अणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थ विद्युल्लेखे भास्वरा नीवारशोकवर्तन्वि पीताभास्यात्तनोपमा तस्याशिखाजा मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवस्येन्द्र सोऽक्षरः परमस्वराट् ऋतगुम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ओर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकम् वीर्याणि प्रवोचम्
यः पार्थिवानि विभमेरजागंसि यो अस्कभायदोत्तरगं शतस्तं विचक्रपाण तेधोरुघायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्नप्तेऽर्थो विष्णोस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे स्वाहा।